वासुदेवं सदानन्दतीर्थ नन्दसन्दोहसंलानशीलं स्वामिनं सच्चिदानन्दरूपं नन्दयामो वयं नन्दसूनुं वासुदेवं सदानन्दतीर्थ नन्दसन्दोहसन्दानशीलं स्वामिनं सच्चिदानन्दमूर्तिं नन्दयामो वयं नन्दसूनुं श्रीहनुमन्तमेकान्तभाजं राघवश्रीपादाम्बोजभृङ्गं मारुतिं प्राणिनां प्राणभूतं नन्दयामो वयं नन्दितीर्थं श्रीहनुमन्तमेकान्तभाजं राघवश्रीपदाम्बोजभृङ्गं मारुतिं प्राणिनां प्राणभूतं नन्दयामो वयं नन्दितीर्थं भीमरूपं परोपेयिवांसं भारतं भारतश्रीललामं भूभरध्वंसि संभारतीशं नन्दयामो वयं नन्दितीर्थं भीमरूपं परोपेयिवांसं भारतं भारतश्रीललामं भूभरध्वंसि संभारतीशं नन्दयामो वयं नन्दितीर्थं देवचूडामणिं पूर्णबोधं कृष्णपादारविन्दैकदासं चिन्तचिन्तामणिं पुण्यभाजां नन्दयामो वयं नन्दितीर्थं देवचूडामणिं पूर्णबोधं कृष्णपादारविन्दैकदासं चित्तचिन्तामणिं पुण्यभाजां नन्दयामो वयं नन्दितीर्थं मायि गोमायुमायान्धकार ध्वंसमार्ताण्डमूर्तीयमानं सज्जनानन्दसन्दोहधेनुं नन्दयामो वयं नन्दितीर्थं मायि गोमायुमायान्धकारध्वंसमार्ताण्डमूर्तीयमानं सज्जनानन्दसन्दोहधेनुं नन्दयामो वयं नन्दितीर्थं इन्दिरानन्दमानन्दमूर्तिं सुन्दरीमन्दिरामिन्दुकान्तिं नन्दितीर्थं च वन्दे तदिष्टं दासमेषां तथा तत्त्वदीपम् इन्दिरानन्दमानन्दमूर्तिं सुन्दरीमन्दिरामिन्दुकान्तिं दासमेकं तथा तत्त्वरूपं नन्दयामो वयं नन्दितीर्थम् इति श्री कल्याणी देवी विरचितं लघुवायुस्तुतिः सम्पूर्णं भारतीरमणमुख्यप्राणान्तर्गत श्रीकृष्णार्पणमस्तु।